ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु स्वार्थिकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 17 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ तावत् वयं तत्र अरुर्मनुश्चक्षुश्चेतोरहोरजसान् लोपश्च इत्यस्य सूत्रस्य उदाहरणानि दृष्टवन्तः। तत्र क्रमशः अरू करोति, उन्मनी स्यात्, उच्चक्षु करोति, उच्चेती करोति, विर्ही करोति, विरजी करोति इत्यादीनि उदाहरणानि तत्र अस्माभिः पठितानि। ततः विभाषासातिकार्सने इति सूत्रं पठितं। द्विविषये सातिर्वा स्यात् साकल्ये, तत्र कार्सनमित्यस्य साकल्यार्थः दृष्टः पठितः। तत्रैव अग्निसात् इति उदाहरणं साधनीयं। तत्र सात् आदेशप्रत्ययोः इत्यनेन सूत्रेण षत्वं यथा न प्रवृत्तं स्यात् तदर्थं षत्वनिषेधविधायकं सूत्रम् अष्टमाध्यायस्य पठितं सात्पदाद्योः इति। सस्यषत्वं न स्यात्, नाम सात् इत्यस्य सस्य पदादौ च विद्यमानः यः सकारः तस्य। अतः दधिसिञ्चति इत्यत्र सिञ्चति इत्यस्य सकारस्य षत्वं न भवति आदेशप्रत्ययोः इत्यनेन। किञ्च सात् इति प्रत्ययस्य तत्र अवयवभूतः यः सकारः आदेशः सत्यं प्रत्ययावयवभूतः यः सकारः तस्य आदेशप्रत्ययोः इत्यनेन षत्वं न भवति सात्पदाद्योः इति निषेधेन। अतः कृत्स्नं शस्त्रम् अग्निः सम्पद्यते, अग्निः सात् भवति इति तत्र प्रयोगः भवति, न तु अग्निशात् इति, तत्तु अशुद्धम्। महाविभाषया वाक्यमपि भवति इति तत्र उक्तं। ततः कार्त्स्ने किम् एकदेशेन शुक्ली भवति पटः इति प्रत्युदाहरणं तत्र दृष्टं। ततः अभिविधौ सम्पदा च इति अग्रे अस्माभिः तत्र सूत्रं पठितं। सम्पदा कृभ्वस्तिभिश्च योगे सातिर्वा स्याद् व्याप्तौ, अविविधौ अर्थात् व्याप्तौ इति अर्थः तत्र दृष्टः। पक्षे कृभ्वस्ति योगे च्विः इति पठितं। कथयति सम्पदा तु वाक्यमेव इति। सम्पदा योगे सति तु वाक्यमेव भवति इति। अतः अग्निसात् सम्पद्यते, अग्निसात् भवति शस्त्रम्, अग्निः भवति, जलसात् सम्पद्यते, जली भवति लवणम् इति इमानि उदाहरणानि तत्र दृष्टानि। सम्पदा तु वाक्यमेव, नाम सम्पद्धातोः योगे तत्र सात् प्रत्ययः भवति, पक्षे च्विः न भवति, तत्र सादेव भवति, पक्षे वाक्यमेव भवति, च्विः प्रत्ययो न भवति इति। यतः कृभ्वस्ति योगे इत्येतेषामेव योगे सति च्वेः विधानात् इति अयं विषयः व्याख्यायां सविस्तरम् अस्माभिः विचारितः। ततः तत्र कार्त्स्न्यम् अभिविधिः इत्यनयोः भेदः अपि स्पष्टीकृतः। मूले उक्तम् एकस्याः व्यक्तेः सर्वावयवावच्छेदेन अन्यथाभावः कार्त्स्न्यं, बहूनां व्यक्तीनां किञ्चिदवयवावच्छेदेन अन्यथाभावं त्वभिविधिः इति तत्र उक्तम्। अनयोः पङ्क्त्योः अपि सरलार्थपूर्वकम् अस्माभिः अर्थावगमनं कृतं। ततः तदधीनवचने इति सूत्रं पठितं। सातिः स्यात् कृभ्वस्तिभिः सम्पदा च योगे इति तस्य अर्थः दृष्टः। तदधीनवचने तत्र गम्यमाने, तदधीनार्थे गम्यमाने।
राजसात् करोति राजसात् सम्पद्यते राजाधीनम् इत्यर्थः भवति तस्य इति मूले एव उक्तम्। देये त्रा च इति अग्रे सूत्रं पठितं। तदधीने देये त्रा स्यात् सातिश्च गृह्णादियोगे इति तस्य अर्थः पठितः। विप्राधीनं करोति विप्रत्रा करोति विप्रत्रा सम्पद्यते पक्षे विप्रसात् करोति इत्यादीनि उदाहरणानि तत्र दृष्टानि। देये किं राजसात् भवति राष्ट्रम्। प्रकृते राष्ट्रं देयं नास्ति, अधीनत्वं तु स्यान्नाम, परन्तु देयत्वं नास्ति तत्र इति कृत्वा प्रकृते त्रा प्रत्ययो न भवति, अन्यथा राजत्रा भवति राष्ट्रम् इति अनिष्टं रूपम् अत्रापि भवति स्म। अतः एव देये इति पदग्रहणं सूत्रे कृतम्। एवं खलु। ततः परं सूत्रम् अस्माभिः आरब्धं देवमनुष्यपुरुषपुरुमर्त्येभ्यो द्वितीया सप्तम्योर्बहुलम्। अस्य सूत्रस्य तत्र अर्थः दृष्टः। नाम ये परिगणिताः देवादयः सूत्रे तेभ्यः द्वितीयान्तेभ्यः सप्तम्यन्तेभ्यः च त्रा इति प्रत्ययो भवति इति अर्थः दृष्टः। तावदेव। अस्य उदाहरणानि तु अस्माभिः अग्रे अधुना वर्तन्ते पठनीयानि। समीचीनं। ततः प्रकृते अग्रे सर्तव्यं वर्तते, परन्तु गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः काः पठिताः तदपि एकवारं स्पृशामः। आम्, नाम अस्य सूत्रस्य आरम्भः एव कृतः। देवमनुष्यपुरुषपुरुमर्तेभ्यो द्वितीया सप्तम्योर्बहुलम् एभ्य इति देवमनुष्यपुरुषपुरुमर्त्य इत्येतेभ्य इत्यर्थः अत्यन्तस्वार्थिकोऽयमिति साति इति कृभ्वस्तियोगे इत्यपि निवृत्तम्। अत्यन्तस्वार्थिकप्रत्ययः त्रा इति यः उच्यमानः वर्तते, परन्तु एभ्य एव शब्देभ्यः इति। ततः उदाहरणम् इदानीं पठनीयम् अस्ति अस्माभिः। किञ्च अस्माकं क्रमे तद्धितेषु स्वार्थिकप्रकरणस्य अस्य 18 पाठः क्षन्तव्यः। स्वार्थिकप्रकरणस्य अस्य 18 पाठः अस्माकं क्रमे अयम् आरब्धो भवति। आम्, तर्हि देवमनुष्येत्यादिसूत्रस्य तत्र उदाहरणं द्रष्टव्यं। देवत्रा वन्दे रमे वेति। तत्र देवत्रा इति साधनीयं वर्तते। देवत्रा वन्दे रमे वा। कथम् अत्र नाम कः अर्थः कथयति? देवान् वन्दे देवेषु रमे इति वा अर्थः भवति। पश्यन्तु, यथा सप्तम्यन्तात् इत्युक्तं खलु, वयं द्वितीयान्तात् सप्तम्यन्तात् अयं त्रा प्रत्ययः भवति इति खलु उक्तम्। अतः देवान् वन्दे इत्यर्थे देवशब्दात् द्वितीयान्तात् त्रा प्रत्ययः, एवं खलु। द्वितीयायाः तु सुबोधातुप्रातिपदिकः इत्यनेन लुक्। एवं किल। ततश्च देवेषु रमे, मूले उक्तं खलु रमे नाम अहं रमे, अहं देवेषु रमे। तर्हि सप्तम्यन्तादपि तत्र अयं प्रत्ययः भवति। देवत्रा तर्हि विशिष्टः अयं प्रयोगः भवति। सम्यक्। तत्र अन्यानि उदाहरणानि स्वयमेव साधयितुं शक्यन्ते अध्येतृभिः इति कृत्वा अविशेषान् नोक्तानि मूले। व्याख्यात्रा तु उच्यमानानि सन्ति। मनुष्यत्र पुरुषत्र। पश्यन्तु, द्वितीयशब्दः मनुष्यः इति अस्ति खलु। अतः मनुष्यत्रा वन्दे, अथवा वन्दे इत्येव भवितव्यम् इति नास्ति। मनुष्यत्रा आह्वयामि, मनुष्यत्रा विश्वसिमि, एवं एवमेव पुरुषत्रा
पुरुषत्र वन्दे पुरुषत्र रमे, अथवा यः कोऽपि क्रिया या कापि भवितुमर्हति। पुरुशब्दः वर्तते अग्रे, पुरुशब्दः बहुलपर्यायः इति। बहुलार्थे अयं पुरुशब्दः प्रयुज्यते। तदेव किमपि पुरून् गच्छामि अथवा पुरुषु तिष्ठामि किमपि, अथवा पुरुत्रा किमुदाहरणं, पुरुत्रा इति उदाहरणं सेत्स्यति। अव्ययम् इदं, त्रा प्रत्ययान्तम् अव्ययम्। एवमेव मर्त्य इति शब्दोऽपि वर्तते खलु। अतः मर्त्यं गच्छामि अथवा मर्त्यं पश्यामि, मर्त्यत्र इति प्रयोगः भविष्यति। व्याख्यात्रा उक्तः एव सः प्रयोगः, मर्त्यत्र पश्यामि अथवा तदेव मर्त्यत्र भवामि, अर्थात् मर्त्यलोके मर्त्ये भवामि इति। अग्रे व्याख्याता इङ्गितं करोति, अन्यत्रापि इति मूले पश्यन्तु। बहुलोक्तेः अन्यत्रापि नाम क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः इति खलु उच्यते। क्वचिद् विभाषा क्वचिदन्यदेव, नाम परिगणिताः सन्ति ये शब्दाः, तेभ्यः अन्येपि शब्दाः वर्तन्ते येभ्यः त्रा प्रत्ययः भवति, अतः तत्र बहुलग्रहणसामर्थ्यात् साधनीयम्। मूले तु उक्तं किं, बहुत्रा जीवतो मनः, जीवतः मनः बहुत्रा गच्छति इति वक्तव्यं। बहुशब्दादपि भवति, द्वितीयान्तात् चेत् इत्थम्, अथवा जीवतः मनः बहुत्रा रमते सप्तम्यन्तादपि अयं त्रा प्रत्ययः उक्तः एव खलु। अग्रे कथयति, देवादिभ्यः अन्यत्रापि इति भावः। आम्, अस्य उदाहरणस्य विषये अपि कथयन्नस्ति अग्रे, बहुत्रा जीवतो मनः इति कथयति। जीवतः जन्तोः मनः, जीवतः इति शत्रन्तः प्रयोगः तत्र। जीवतः जन्तोः मनः बहुषु विषयेषु गच्छति, बहून् व्याप्नोति इत्यर्थः इति अयं कश्चन विशेषः अस्मिन् सूत्रे अत्र भवति। इदानीं सन्धिप्रकरणे अव्यक्तानुकरणस्यात् इतौ इति तत्र पठति पठिति इत्यादीनि रूपाणि यानि दृष्टानि तत्र इमानि डाच इदं डाच प्रत्ययविधायकं सूत्रं तत्र स्मृतम् आसीत् अस्माभिः प्रकरणानुरोधेन, तद् अधुना अत्र तद्धितेषु पठ्यते। सूत्रं वर्तते, अव्यक्तानुकरणाद्व्यजवरार्धादनितौडाच् इति। पदपरिचयमादौ प्राप्नुमः। अव्यक्तानुकरणात् इति पञ्चम्यन्तं प्रथमं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं च। ततः द्वितीयं पदं प्रकृते भवति द्व्यच्, द्व्यजवरार्धादनितौ डाच् इति नैव, द्वितीयं पदं द्व्यजवरार्धात् इति भवति। अव्यक्तानुकरणात् इत्यस्यैव विशेषणत्वेन तिष्ठति। द्व्यजवरार्धात् इति कथं तस्य विग्रहः अपि द्रक्ष्यते, पदपरिचयः एव सद्यः भवतु। अनितौ इति तृतीयं पदं भवति, सप्तम्यन्तं भवति, डाच् इति प्रथमान्तं भवति। एवं किल। तर्हि अव्यक्तानुकरणात्, अव्यक्तस्य अनुकरणम् अव्यक्तानुकरणं, तस्मात् अव्यक्तानुकरणात् षष्ठी तत्पुरुषः भवति। द्वयोः अचोः समाहारः द्व्यच्, द्व्यजवरार्धात् इति खलु। तत्र द्व्यज अवरार्धात् एवं खलु, नाम द्व्यच् इति साधितं खलु।
द्व्यज एव अवरम अर्थात न्यूनम, द्व्यजवरम, द्व्यजवरञ्च एतद् अर्धञ्च, द्व्यजवरार्धं, तस्मात् द्व्यजवरार्धात्, एवं विग्रहः अत्र द्रष्टव्यः। विशेषः ज्ञास्यते अग्रे सूत्रार्थः यथा अस्माभिः द्रक्ष्यते। अनितौ न इतिः अनितिः तस्मिन् अनितौ डाच्, डाच् इति प्रथमान्तं भवति। एवं किल प्रकृते कृभ्वस्तियोगे सम्पद्ये कर्तृच्युः इत्यस्मात् कृभ्वस्तियोगे इति अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकाः तद्धिताः एते च अनुवर्तन्ते। किं कथयति व्याख्याता इति पश्यामः अधुना। कथयति यत्र ध्वनौ अकारादयः वर्णविशेषाः न व्यज्यन्ते सः अव्यक्तः ध्वनिः। एवं खलु वयम् आदिनम् आत्मानं परितः बहून् तादृशान् शब्दान् जायमानान् शृणुमः। क्वचित् यन्त्रं प्रचलद् वर्तते, अधुनैव एकम् आटोयानम् इतः मम पुरस्तात् गतं, वायोः मन्दमन्दशब्दः जायमानः वर्तते। सः कश्चन शब्दः, तत्र वर्णप्रतीतिः न भवति। कः वर्णः अत्र स्फुटः नाम यथा अहम् अत्र भवतां पुरतः भाषमाणः वर्ते, तत्र केचन वर्णाः मया भाष्यमाणाः वर्तन्ते, ते तु व्यक्ताः वर्तन्ते। आम्, एतेन कश्चन ध्वनिः उच्चार्यमाणः वर्तते, तत्र एते वर्णाः सन्ति। एवं खलु। परन्तु यत्र सामान्येन ध्वनिः श्रूयते, तद् मृदङ्गभेर्यादीनाम् अथवा यन्त्रादीनाम् अथवा वायोः प्रवाहेन यः शब्दः श्रूयते, ते तु शब्दाः तथा स्फुटाः न भवन्ति। तद्विषये एव कथयति यत्र ध्वनौ नाम यस्मिन् ध्वनौ अकारादयः वर्णविशेषाः न व्यज्यन्ते, नाम ते वर्णविशेषाः तत्र व्यक्ताः न भवन्ति, न ज्ञायन्ते, सः अव्यक्तः ध्वनिः। तस्य अनुकरणम् अव्यक्तानुकरणं, तादृशस्य अनुकरणम् अव्यक्तानुकरणं भवति इति अत्र अवगन्तव्यम्। अनुकरणं वयं कुर्मः, यथा क्वापि किमपि पतितं पट्, तत्र पडत् एवं किमपि ध्वनिः जातः, अस्माभिः तस्य अनुकरणमेव कृत्वा कथञ्चित् तत्र वर्णकल्पना कृता। आम्, एषः ध्वनिः जातः पटत् इति ध्वनिः, नाम तत्र एते वर्णाः श्रूयमाणाः इव वर्तन्ते इति अनुकरणं वयं कुर्मः। कथयति द्व्यजवरार्थशब्दं व्याचष्टे। द्व्यजवरार्थशब्दस्य तत्र विग्रहपूर्वकम् अथवा तदेव कथमस्य व्याख्या द्व्यजवरार्धात् इति वर्तते खलु। एतेन भवद्भिः किम् अवगन्तव्यमिति स्वयं ग्रन्थकारः कथयन् अस्ति। एवं खलु कथयति। द्व्यजिति मूले पश्यन्तु। द्व्यच् अवरं न्यूनं, द्वौ अचौ यस्य विग्रहः द्व्यच्, द्वौ अचौ यस्य अथवा यस्मिन् वा। अवरं व्याचष्टे नाम अवरं कथयति, अवरम् इत्यस्य अर्थं कथयति। न्यूनमिति, अवरम् अर्थात् न्यूनम्। अग्रे कथयति द्व्यजेव अवरं न्यूनसङ्ख्याकम् इति सामानाधिकरण्येन अन्वयः इति। एवं खलु द्व्यच् इत्येव अवरम् इति कर्मधारयः। एवं खलु अग्रे कथयति न तु ततो न्यूनं, मूले उक्तं खलु पश्यन्तु। द्व्यच् अवरं न्यूनं, न तु ततो न्यूनं नाम ततोपि न्यूनं न भवेत्, नाम एकाच्कम् इति न स्यात्, द्व्यच्कमेव अपेक्षितम् अत्र। यस्य ध्वनेः अनुकरणं क्रियते येन शब्देन सः शब्दः एकाच्क एव अपेक्षितः। एवं खलु अग्रे कथयति फलितमाह अनेकाच् इति यावत्, मूले उक्तं खलु अनेकाच् इति यावत्।
अवरतः अच् द्वयमपेक्षितं ततः ऊर्ध्वं तत्र अनेकः अच् अपि भवितुम् अर्हति इति सद्यः अर्थः ज्ञायमानः वर्तते। अग्रे वयम् उदाहरणेषु द्रक्ष्यामः। परन्तु अवरतः अच् द्वयमपेक्षितं ततः न्यूनं तु न, एकाच् वर्तते यदि अनुकृते शब्दे तत्तु न अत्र स्वीकरिष्यते। तादृशम् अर्धम् इति नाम तादृशं द्व्यजवरं यद्वर्तते, द्व्यजवरञ्च अर्धञ्च, तादृशम् अर्धं नाम द्व्यजवरम् अर्धं यद्वर्तते यस्य तस्मात् डाच् स्यात् कृभ्वस्ति योगे। तस्मात् डाच् इति प्रत्ययः भवति कृभ्वस्ति योगे। इदानीं कस्य अर्धम् इति उक्तं तत्सर्वं स्पष्टीभविष्यति। द्वित्वं करिष्यामः, तस्य द्वित्वस्य अर्धभागः यः वर्तते तत्र अवरतः अच् द्वयम् अपेक्षितम् इति अग्रे स्पष्टीभविष्यति। कथयति अग्रे, अनेकाच्कम् अर्धं भागः यस्य तत् द्व्यजवरार्थं। द्व्यजवरार्थम् आहत्य तस्य अर्थः इत्थं ज्ञेयः। अनेकाच्कम् अर्धं भागः यस्य तद् द्व्यजवरार्थं भवति तस्मात्, एवं खलु, डाच् प्रत्ययः भवति, एवं खलु। कृभ्वस्तिभिर्योग इति मूले उक्तं खलु, कृभ्वस्तिभिर्योगे। कथयति, मण्डूकप्लुत्या तदनुवृत्तेरिति भावः। दूरे अस्ति खलु तत् सूत्रं, तावत् समीपे नास्ति। अतः मण्डूकप्लुतिन्यायेन प्रकृते कृभ्वस्तियोगे इति लभ्यते। कृभ्वस्तियोगे सम्पद्यकृतऋच्विः इत्यस्मात् इति भावः। कथयति, तथा च नाम किं फलितं नाम सूत्रार्थः सरलीकृत्य उच्यमानः वर्तते व्याख्यात्र। कथयति, तथा च अनेकाच्कभागयुक्तात् अव्यक्तानुकरणात् शब्दात्, नाम अनेकः अच् तस्मिन् स्यात्, तादृश अनेकाच्कः भागयुक्तात् अव्यक्तानुकरणात् शब्दात्, नाम अव्यक्तानुकरणः यः शब्दः तस्मात् कृभ्वस्तियोगे डाच् स्यात् इति फलितं। न, कृभ्वस्तियोगे तत्र डाच् इति प्रत्ययः भवति इति अर्थः तत्र लब्धो भवति इति। इति अर्थः। सम्यक्। इदानीं तत्र उदाहरणं द्रष्टव्यं, परन्तु तदर्थं तत्र कश्चन शब्दः स्वीकर्तव्यः। उदाहरणं द्रष्टव्यं, किञ्च तत्र उदाहरणसाधनाय अपेक्षितानां वार्तिकानामपि अग्रे पठनं कर्तव्यं। कथयति अग्रे, अथ पटच्छब्दः। कः शब्दः? पटत्, तकारान्तः, नाम तदेव अव्यक्तानुकरणभूतः। कश्चन वृक्षः पतितः अथवा क्वापि किमपि पतितं, तत्र पटत् इति ध्वनिः कश्चन जातः, सः ध्वनिः अत्र अस्माभिः अनुक्रियते। तदेव कथयति, पटच्छब्दात् अव्यक्तानुकरणात् डाचमुदाहरिष्यन्, नाम डाच् प्रत्ययः उदाहरिष्यते, नाम डाच् प्रत्ययः अत्र विधास्यते, अथवा डाजन्तम् अत्र रूपं प्रयोगः अत्र उदाहरिष्यते। उदाहरिष्यन् कः? ग्रन्थकारः। पटच्छब्दस्य द्विर्वचनमाह। पटच्छब्दः यः अस्ति तस्य द्वित्वं भविष्यति, द्वित्वानन्तरमेव तस्य अर्धभागः यः वर्तते तस्मिन् अवरतः तत्र अच्द्वयं लप्स्यते खलु, द्व्यच्त्वं तस्य भविष्यति खलु, एवं किल। अथ दुर्वचनमाह किमाह? डाचि विवक्षिते द्वे बहुलम् इति मूले अस्ति वार्तिकम्।
एवं खलु। डाचि इति सप्तम्यन्तं वर्तते। विवक्षिते इत्यपि सप्तम्यन्तं, द्वे इति द्वितीयान्तं नैव, प्रथमा विभक्तेः द्विवचनान्तं, नित्यद्विवचनान्तं। बहुलम् इति प्रथमान्तं। सम्यक् कथयति अग्रे। नाम वार्तिकस्य अर्थः वार्तिकं दृष्ट्वैव स्फुटः भवति। नाम डाच् यत्र विवक्षितः वर्तते, विहितः वर्तते इति नोक्तं वर्तते, विवक्षितः वर्तते यत्र डाच्, तस्मिन् डाचि विवक्षिते द्वे भवतः बहुलत्वेन। कथयति अग्रे व्याख्याता। यद्यपि सर्वस्य द्वे इति प्रकरणे, अग्रे द्वित्वप्रकरणे पठिष्यते सूत्रमिदं, किं सर्वस्य द्वे इति प्रकरणे डाचि द्वे भवतः इति वक्तव्यम् इत्येव भाष्ये वार्तिकं पठितम्। भाष्ये तु डाचि द्वे भवतः इत्येव दृश्यते। तत्र डाचि परतः इति नार्थः। डाच् परतः अपेक्षित एव इति अर्थः नास्ति। तथा सति डाचि सति पटच्छब्दस्य दुर्वचनं। नाम डाच् परतः आदौ अपेक्षितः, तदनन्तरं पटच्छब्दस्य द्वित्वं भवति। कथयति सति च द्विर्वचने अर्धस्य अनेकाच्त्वात्। द्विर्वचनं यदा भवति तदा तस्य अर्धभागः यः वर्तते, अर्धभागः नाम पूर्वखण्डः। पटत् पटत् इत्यत्र प्राक्तनः पटत् इति। कथयति सति च द्विर्वचने अर्धस्य अनेकाच्त्वात्, नाम तस्य अनेकाच्त्वात् डाच् इति अन्योन्याश्रयपत्तेः नाम अन्योन्याश्रयः भवति। डाचि द्वित्वम् इत्युच्यते। नाम डाच परतः आदौ आगच्छेत् तदा द्वित्वं भवति। द्व्यजवरार्धादनितौ डाच् इति कथयति। नाम अव्यक्तानुकरणं स्यात्, क्षन्तव्यः, अव्यक्तानुकरणात् द्व्यजवरार्धादनितौ डाच् इति कथयति यत् यस्य पूर्वभागे अवरतः, नाम यस्य अर्धम् अवरतः द्व्यजवरं स्यात्, अवरतः अच द्वयं तत्र स्यात्, ततः डाच् भविष्यति। तर्हि आदौ डाच् वा द्वित्वं वा इति अन्योन्याश्रयः अत्र फलति, अन्योन्याश्रयः अत्र उत्पद्यते। सः तु दोषः। अतः तद्दोषवारणाय, कुतः, यतोहि डाचि परतः एव खलु द्वित्वं भविष्यति, अतः तद्दोषवारणाय तत्र नाम डाचि परतः द्वित्वम् अथवा द्वित्वम् आदौ भवतु, तस्य यः उक्तः तस्य आदौ नाम अव्यक्तानुकरणः यः शब्दः तस्य द्वित्वं भवतु, तदनन्तरं तस्य पूर्वभागे अवरतः द्वौ अचौ लप्स्येते, एवं खलु, ततः डाच् भवतु इति सर्वम् अन्योन्याश्रयः अत्र उत्पद्यते खलु। स तु दोषः। अन्योन्याश्रये सति तु कार्याणि न सम्भवन्ति। तर्हि न च डाच् भविष्यति न च द्वित्वं भविष्यति। कथयति अतः डाचि विवक्षिते इत्याश्रितम्। डाचि विवक्षिते इति अर्थः अत्र स्फुटतायै उच्यते इति भावः। भाष्ये तु डाचि द्वे इति वक्तव्यम्, परन्तु भाष्ये अपि डाचि विवक्षिते इत्येव अर्थः अभीप्सितः वर्तते। तत्र अन्योन्याश्रयदोषस्य परिहारार्थं तत्र तादृशः अर्थः अस्माभिः ग्राह्यः। कथयति एवञ्च डाचि विवक्षिते पटच्छब्दस्य द्विर्वचने सति, डाचि विवक्षिते पटच्छब्दस्य द्विर्वचनं भवति, द्वित्वम् अत्र भवति। अस्मिन् द्विर्वचने सति पटत् इत्यस्य अनेकाच्कार्धभागयुक्तत्वात् डाच् सूपपादः। इदानीं पटत् इति आयातं, पटत् इत्यस्य अर्धं कः भागः वर्तते इति चेत् प्रथमः पटति इति शब्दः, तत्र अवरतः अच्द्वयं वर्तते इति चेत् अस्ति। अतः अस्मात् डाच् इदानीं सूपपादः नाम सरलतया उपपादयितुं शक्यते भवत्येव।
अधुना डाच् सिद्धः। डाच् सिद्धश्चेत् तर्हि तत्र अस्माकं सविधे स्थितिः भवति पटत् पटत् करोति, तत्र कृभ्वस्तियोगः अपि अपेक्षितः खलु, अतः करोति इति स्थिते पटत् आकः डाच् वर्तते, डाचः तदेव तत्र डचौ इतौ भवतः एव अवशिष्यते। अतः पटत् पटत् करोति इति स्थिते प्रक्रियां दर्शति। नित्यमाम्रेडिते डाच् इति मूले पश्यन्तु, पुनः वार्तिकमस्ति तत्र। नित्यमाम्रेडिते डाचीति वक्तव्यम्। कोऽर्थः? तत्र नित्यम् इति प्रथमान्तं भवति, आम्रेडितम् इत्यपि आम्रेडिते इति सप्तम्यन्तं भवति, डाचि इति सप्तम्यन्तं भवति, इति अव्ययं भवति, वक्तव्यम् इति प्रथमान्तं भवति। कथयति व्याख्याता एकः पूर्वपरयोः इत्यधिकारे पररूपप्रकरणे नाम्रेडितस्यान्त्यस्य वा इति सूत्रभाष्ये इदं वार्तिकं पठितम्। सपादसप्ताध्याय्यः विषयः एषः। एवं खलु डाच् परमिति नाम स्वयं मूले अस्य वार्तिकस्य अर्थं कथयन् अस्ति ग्रन्थकारः। किं कथयति? आम्, कथयन् अस्ति डाच् परं यदाम्रेडितं तस्य परमाम्रेडितम् इति पूर्वं पठितमस्ति खलु अस्माभिः। यस्य द्वित्वं क्रियते तस्य परम् आम्रेडितसंज्ञकं भवति। कथयति डाच् परं यदाम्रेडितं तस्मिन् परे, नाम तादृश आम्रेडितसंज्ञकः यदा परतः भवति पूर्वपरयोः वर्णयोः पररूपं स्यात् इति। नाम पूर्वपरयोः वर्णयोः पररूपं भवति। तर्हि डाचि परतः आम्रेडितसंज्ञकः कः? द्वितीयः पटत्। तस्मात् पूर्वं कः अस्ति? प्रथमपटत् इत्यस्य तकारः, परतः कः वर्तते? पकारः। अनयोः द्वयोः स्थाने किं भविष्यति? पररूपं भविष्यति। यतोहि एकः पूर्वपरयोः इत्यस्मिन् अधिकारे इदं पठ्यते इति भावः। तदेव व्याख्याता कथयति डाच् परं यस्मात् इति विग्रहः। डाच् परम् इत्यत्र यद् मूले उक्तं तस्य अग्रे इङ्गितं करोति पकार इति मूले पश्यन्तु। इति तकारपकारयोः पकारः। एवं खलु पटत् पटत् करोति इति खलु स्थितिः आसीत्। अतः पटत् इति प्रथमः पटत् इति यः वर्तते तस्य यः तकारः, द्वितीयः पटत् इति यः वर्तते तस्य पकारः, अनयोः तकारपकारयोः पकार एव भवति इति भावः। का स्थितिः लभ्यते? पटत् आकरोति कथयति इति स्थिते, नाम पटपटत् आकरोति इति स्थिते डित्वात् तिलोपे। एवं खलु डाच् डित् वर्तते, अतः टेः इत्यनेन अस्य लोपः भवति। पटपटत् इत्यत्र अत् इति यः टिभागः तस्य लोपः भवति। पटपट पटपटा करोति इति रूपमित्यर्थः। डाच् प्रत्ययान्ताः गतिसंज्ञकाः भवन्ति। एवं किल? ऊर्यादिच्युडाचश्च इति पूर्वं पठितं वर्तते अस्माभिः। अतः ते प्राग्धातोः गत्युपसर्गसंज्ञाः धातोः प्राग् उपयुज्यन्ते। अतः प्रकृते पटपटा करोति इत्यत्र समासः शास्त्रीयः इति न शङ्कनीयं, परन्तु पटपटा इति गतिसंज्ञकस्य प्राक्प्रयोगः ते प्राग्धातोः इत्यनेन। अतः इदं रूपं सिद्ध्यति पटपटा करोति इति विशेषः। अधुना दलप्रयोजनानि अत्र वर्तन्ते। सर्वादौ पृच्छति अव्यक्तानुकरणात् इति किम्? अस्य विषये व्याख्यात्रा किमपि नोक्तम्, अस्माभिः अवगन्तव्यम्। अव्यक्तानुकरणादेव भवति। अव्यक्तानुकरणः ध्वनिः नास्ति, व्यक्तः एव ध्वनिः अस्ति, तर्हि अयं डाच् न भवति इति भावः। मूले पश्यन्तु, प्रत्युदाहृतम् ईषत् करोति। ईषत् करोति किमपि अव्यक्तस्य अनुकरणं नास्ति। ईषत्तु प्रसिद्धम् अव्ययम् अस्ति भोः।
अतः अत्र डाच् न सम्भवति। अग्रे कथयति द्व्यजवरार्धात् किं षत् करोति, नाम अवरतः द्वौ वचौ अपेक्षितौ, अतः षत् करोति। षत् इत्यत्र तु एक एव अचः वर्तते। डाचि विवक्षिते अस्य द्वित्वं कृतं चेदपि पूर्वखण्डे एकः एव अच् अस्ति इति कारणात् डाच् एव अत्र न सम्भवति। सम्यक्, अतः षत् करोति इत्येव वक्तव्यम्। अन्यथा शशता करोति इति किमपि अनिष्टं रूपं भवति स्म इति भावः। आम्, अग्रे कथयति अवरेति किमिति। मूले पश्यन्तु, अवरः इति किम्, अर्थात् अस्य प्रश्नस्य अर्थं बोधयति। द्व्यजर्धाद् इत्येवास्तु इत्यर्थः। एवं खलु, द्व्यजवरार्धात् इति कुतः उच्यते? द्व्यजर्धात् इत्येव उच्यते, इत्येव उच्यताम्। अवरग्रहणं कुतः? नाम अवरतः, नाम न्यूनातिन्यूनं तत्र अचद्वयम् अपेक्षितम् इति वक्तुं तत्र अवरतः इति कुतः उक्तम्? अर्थात् अवरतः द्वयम् अपेक्षितम् एव, तत्र न्यूनातिन्यूनं द्वयं तु अपेक्षितं, परन्तु ततोपि अधिकाः सन्ति चेदपि अयं डाच् भविष्यति। अधिकानां क्लेशो नास्ति, परन्तु अवरतः द्वयम् अपेक्षितम्, एकस्तु नापेक्षितः। अतः तत्र साध्यते घरटा करोति। पूर्वं धान्यस्य पेषणाय यन्त्राणि भवन्ति स्म खलु, जलेन जलचक्रं, घराट् इति तत्र प्रान्तीयासु भाषासु उच्यते। घरट एवं तत्र शब्दः जायते। तदेव कथयति घरटत् इति अव्यक्तानुकरणात् डाचि द्विर्वचने पररूपे टिलोपे रूपं, नाम घरटा करोति, घरटत् डाच् करोति। तदेव प्रकृते डाचि विवक्षते द्विबहुलमिति कृतमेव, द्वित्वं कृतमेव। तस्य परमाम्रेडितम् इत्यपि ज्ञायते एव। नित्यमाम्रेडिते डाचि इति वक्तव्यमित्यनेन तत्र पूर्वपरयोः स्थाने पररूपमपि भवति। प्राक्तनघरटत् इत्यस्य यः तकारः वर्तते, अग्रे च यः घरटत्, द्वितीयस्य घरटत् इत्यस्य यः घकारः वर्तते, तयोः तकारघकारयोः स्थाने पररूपं भवति, अर्थात् घकारः एव भवति। अतः घरटत् डाच् करोति, तिलोपः भवति। घरट आ करोति, घरटा करोति इति रूपं सिद्धं भवति इति कथयति। अस्तु, अस्माभिः तु किं चिन्त्यमानं वर्तते, नाम इदं कुतः उच्यते? इदं नाम प्रकृते अवरग्रहणं कुतः, तदेव कथयति। द्व्यजर्धादित्युक्ते तु अर्धभागस्य घरटत् इत्यस्य, नाम घरटत् इत्यस्य अर्धभागः कः? प्रथमः घरटत् इति भागः। घरटत् इत्यस्य बफच्कत्वात्, नाम अत्र तु बहवः अचः वर्तन्ते, त्रयः अचः वर्तन्ते। डाच् न स्यात् इत्यर्थः, नाम डाचः प्रवृत्तिरेव न स्यात्, परन्तु डाच् तु अपेक्षितः वा न वा? डाच् तु अपेक्षितः। अतः प्रकृते अवरतः, नाम न्यूनातिन्यूनं द्वयमपेक्षितम्। अधिकाः कियन्तो वा स्युः अव्यक्तानुकरणे शब्दे, अव्यक्तानुकृते शब्दे। सम्यक्। इतोपि तत्र मूले उक्तं खलु, व्याख्याता तु कथयति अनेकाच् इत्येवेति। एतद् मूले क्व उक्तं? तदग्रे अस्ति। ततः पूर्वं कथयति अग्रे। तत्रैव यत्र इङ्गितं कुर्वन् अस्ति तद्वाक्यमेव पठामः। कथयति अनेकाच् इत्येवेति। मूले पश्यन्तु, त्रपटा करोति इति अनेकाचः इत्येव सूत्रयितुम् उचितम् इति कथयति। कथयति द्व्यजवरार्धात् इत्यपनीय, नाम एतावद् अनुक्त्वा अव्यक्तानुकरणादनेकाचो नितौ,
डाच् अव्यक्तानुकरणादनेकाचो नितो डाच् इत्येव वक्तव्यं। यतः अच्द्वयमपि अनेकाच् भवति, ततोपि अधिकाः अनेकाच्त्वं भजन्ते, तावदेव इत्येव सूत्रयितुम् उचितम् इत्यर्थः। नाम एवं रीत्या सूत्रं क्रियते तर्हि सर्वमपि सिद्ध्यति। त्रपट् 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 त्रपटा करोति इत्यादयः अपि प्रयोगः तत्तु सिद्ध्यन्ति एव। घरट् घरटा करोति इतिवत् इमानि अपि सिद्ध्यन्ति। वस्तुतः त्रपट् त्रपटा करोति इति पृथक् उदाहरणं, तदनन्तरं पूर्णविरामः स्थापनीयः मूले इति मम भाति। तदनन्तरम् इदम् आरब्धव्यं। किम् अनेकाचः इत्येव भवतां पुस्तके कदाचित् स्यात्, नापि अस्ति तर्हि पूर्णविरामस्य अपेक्षाम् अनुभवामि अहम्। अस्तु, पश्यामः। अग्रे गच्छामः। एवं हि इति नाम यदि अनेकाचः इत्येव यदि क्रियते, तदेव कथयति। अनेकाच् अनितौ इति पाठे सति, मूले उक्तं खलु, मूले पङ्क्तिं पठित्वा गच्छामः। एवं हि डाचि इति परसप्तम्या एव द्वित्वे सुवचेत्यभिधेयम्। द्वित्वे सुवचे इत्यभिधेयम्, सुवचे इत्यवधेयम्, सुवचेत्यभिधेयम् इति अवधेयं। सुवचा इति शब्दः प्रयुक्तो वा? नाम तत्र कथयति खलु मूले। एवञ्च डाचि इति परसप्तम्या एव, नाम तथा चेत् परसप्तमी एव आश्रयितुं शक्यते इति। तत्र डाचि विवक्षिते इति न वक्तव्यं। क्व डाचि विवक्षिते द्वे बहुलं। यदि एवं सूत्रं करोति भवान् अनेकाचो नितौ, तर्हि डाचि विवक्षिते इति अर्थस्य कर्तव्यस्य अपेक्षा नास्ति। तर्हि अनेकाच् अस्ति, तावदेव, तदपेक्षितम्। अतः डाचादौ विधीयतां, तदनन्तरं द्वित्वं क्रियतां, को वा क्लेशः भविष्यति इति भावः। तदेव अस्याः पङ्क्तेः अभिप्रायः। एवञ्च डाच् इति परसप्तमी एव। ओहो हो हो, अस्तु अस्तु अस्तु, इदानीं तत्र अवगतं मया। नाम परसप्तमी एव द्वित्वे सुवचा, परसप्तमी इत्यस्य विशेषणं भवति किं? सुवचा। द्वित्वे कर्तव्ये, नाम डाचि इति परसप्तमी, नाम द्वित्वे, नाम आदौ आमामां द्वित्वे कर्तव्ये इत्येव वक्तव्यम् अत्र। द्वित्वे कर्तव्ये। डाचि इति परसप्तमी एव सुवचा, नाम तत्र डाचि विवक्षिते एतादृशः अर्थः विषयसप्तमीम् आश्रित्य न कर्तव्यः। एवं खलु। परसप्तम्या एव तत्र निर्वाहः भवितुम् अर्हति। यदि अनेकाचः इति उच्यते, अर्थात् तदेव तत्र उक्तं खलु। नाम अव्यक्तानुकरणाद् अनेकाचो नितौ डाच् इत्येव यदि उच्यते तर्हि इति भावः। सम्यक्। ततः कथयति, तदेव उक्तवान् अस्ति व्याख्यातः अपि। अनेकाचः अनितौ इति पाठे सति पठच्छब्दस्य द्वित्वात् प्रागेव अनेकाच्कत्वात् डाच् सम्भवति इति डाचि परतः द्वित्वम् इति वक्तुं शक्यमिति भावः। एवं खलु। अतः डाचि परतः तु तत्र किमुक्तं? पठच्छब्दस्य द्वित्वात् प्रागेव अनेकाच्कत्वं भवति। सत्यं, द्वित्वात् प्रागेव तस्य अनेकाच्त्वं भवति, तस्य द्वित्वं कर्तव्यं। तदनन्तरं तस्य अर्धभागे अनेकाच्त्वम् अन्वेष्टव्यम् इति नास्ति। अतः डाच् विधीयतां, ततः परतः डाचि परतः तत्र द्वित्वम् उच्यताम् इति वक्तुं शक्यते, यदि भवान् तत्र अव्यक्तानुकरणादनेकाचो नितौ डाच् इत्येवं रीत्या सूत्रं करोति इति सूत्रकारस्य कृते कथयति अस्माकं ग्रन्थकारः। परन्तु तथापि ऋषिः स्वतन्त्रः। तस्य वचने समन्वयनार्थम् अस्माभिः डाचि विवक्षिते द्वे बहुलम् इति कथनीयं। सम्यक्। न तु पश्चादागतस्य वार्तिककारस्य तत्र डाचि विवक्षिते द्वे बहुलम् इति अर्थः अपेक्षितः, अतः भवान् सूत्रमेव परिवर्तयतु इति न कथयामः। यतोहि मुनिः स्वतन्त्रः। अत्र इदमेव समाधानं भवतु।
अन्तिमं प्रत्युदाहरणं प्रस्तूयते। अनितौ किं पठिति करोति नाम इति परतः भवति तदा न। कथयति अव्यक्तानुकरणस्य इति पररूपम्। एवं खलु पररूपसन्धौ अस्माभिः पठितं खलु। अतः प्रकृते पररूपं भवति। अव्यक्तानुकरणस्यात् इतौ इति। अतः तदेव पठदिति नाम पठत् इति इत्यवस्थायां पररूपं भविष्यति। पठत् इति पठत् इत्यत्र यः तकारः वर्तते, इति इत्यस्य च इकारः यः वर्तते, अथवा पठत् इत्यत्र टिभागः यः वर्तते तस्य वा इति। सत्यं तस्यैव। तत्र अव्यक्तानुकरणस्यात् इतौ सन्धिप्रकरणे पठितं खलु सूत्रं किमुच्यते? ध्वनेः अनुकरणस्य यः अच्छब्दः तस्मात् इतौ पररूपमेकादेशः स्यात्। पठत् इत्यत्र अत् इति वर्तते खलु। तस्य नाम पठत् इत्यत्र अत् अपि च इ अनयोः द्वयोः स्थाने पररूपं। तर्हि पट् अत् इ अनयोः स्थाने तु इ इत्येव जातः। पट् इति पठिति इति सिद्धं भवति। पठिति करोति। क्रियः अपि योगः तत्र अपेक्षितः न। क्रियः योगः अपेक्षितः इति अपेक्षितं नास्ति। यतः तत्तु डाचः सन्दर्भे। परन्तु डाच् तु अत्र न भवति। कुतः? इति परतः वर्तते, अतः इति भावः। समीचीनम्। इति कश्चन विशेषः। अस्य सूत्रस्यापि च विशेषः अत्र सम्पन्नः। अधुना अग्रे सूत्रं वर्तते। अत्र सूत्रं वर्तते एवं। क्रियो द्वितीयतृतीयशम्बबीजात् कृशौ। क्रियो द्वितीयतृतीयशम्बबीजात् कृशौ इति पदपरिचयः सम्प्राप्तव्यः। क्रियः इति पञ्चम्यन्तं भवति। पञ्चमीविभक्तेः एकवचनान्तं भवति क्रिय इत्यस्य। द्वितीयतृतीयशम्बबीजात् इति पञ्चम्यन्तं भवति। कृशौ इति सप्तम्यन्तं भवति। सूत्रस्य द्वितीयपदे विग्रहः ज्ञेयः। द्वितीयश्च तृतीयश्च शम्बश्च बीजञ्च। द्वितीयतृतीयशम्बबीजं तस्मात् द्वितीयतृतीयशम्बबीजात् इत्येवं विग्रहः ज्ञेयः। ततः किं किं प्रकृते अनुवर्तते इति द्रष्टव्यं किल। अव्यक्तानुकरणस्यात् एतदेतत् अव्यक्तानुकरणात् व्यजवरार्धादिनिदौ डाच् इत्यस्मात् सूत्रात् डाच् इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते च अधिकाराः अत्र सम्बध्यन्ते। व्याख्याता कथयति मूले उक्तं खलु आदौ किं द्वितीयादिभ्य इति तत्र इङ्गितं कुर्वन्नस्ति। मूले पश्यन्तु। द्वितीयादिभ्यः डाच् स्यात् क्रियः एव योगे कर्षणे अर्थे। एवं खलु कर्षणार्थे कृशौ इति उक्तं खलु। कृषिः नाम कर्षणं। कृषिक्षेत्रे यत् कार्यं क्रियते तस्मिन् अर्थे। एवं खलु क्रियः एव योगे कर्षणे अर्थे च गम्यमाने। कथयति व्याख्याता नाम द्वितीयादयः के तद् विच्छिद्य कथयति व्याख्याता। द्वितीयतृतीयशम्बबीज इत्येतेभ्यः इत्यर्थः। कथयति क्रियः एव योगे नाम क्रियग्रहणात् कृभ्वस्तिर्नानुवर्तते इति भावः। विशेषेण क्रियग्रहणं कृतम्, अतः ततः तस्य अनुवर्तनं न भवति। अपि च विशेषेण कृभ्वस्ति योगे सम्पद्यकर्तृच्विः इति सूत्रादारभ्य एतच्च सूत्रं यद् वर्तते क्रियो द्वितीयतृतीयशम्बबीजात् कृशौ कृभ्वस्ति योगे सम्पद्यकर्तृच्विः इत्यत्र यः कृ अस्मिन् सूत्रे च क्रियः इत्यत्र यः ञ पठितः
एतदादाय नाम कृ ञ एतदादाय एकः प्रत्याहारः अस्माभिः निर्मास्यते तिङन्ताधिकारे कृञ्चानुपृज्यते लिटि इति पठनवेलायां तत्र क्रियति प्रत्याहारः तत्र तस्मिन् प्रत्याहारे अत्र ये अस्माभिः चत्वारः धातवः पठिताः कृ भू अस् अपि च सम्पद् एतेषां चतुर्णां धातूनां तत्र चर्चा भविष्यति क्रियं प्रत्याहारः तत्र आगमिष्यति अतः तत्र इमानि सूत्राणि प्रत्याहारसाधनाय स्मर्तव्यानि भविष्यन्ति इति किञ्चित् आगमिष्यमाणकार्यं मया उच्यते तावदेव। अस्तु किं कथयति कृभस्तिर्नानुवर्तते नाम क्रियः एव योगे अत्र इदमुच्यते कथयति मद्रात् परिवापणे इति यावत् क्रियः इत्यनुवर्तते सूत्रमग्रे पठिष्यते मद्रात् परिवापणे तत्सूत्रं यावत् क्रियः इतः इत्यस्य अनुवर्तनं भवति इति भावः एवं किल। तर्हि तत्र मूले कथयति तत्र इङ्गितं करोति बहुलोक्तेरिति मूले पश्यन्तु बहुलोक्तेः अव्यक्तानुकरणात् अन्यस्य डाचि न द्वित्वम् बहुलोक्तिः क्व देवमनुष्यपुरुमर्त्यो इति वा नैव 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 डाचि बहुलं द्वे भवतः सत्यं सत्यं डाचि विवक्षिते द्वे बहुलम् इति खलु उक्तं तत्र बहुलग्रहणं कृतं वर्तते अतः किमुक्तं बहुलोक्तेः अव्यक्तानुकरणात् अन्यस्य नाम अव्यक्तानुकरणात् अन्यः यः शब्दः तत्सम्बन्धी यः डाच् तादृशे डाचि परतः द्वित्वं न भवति इति बहुलग्रहणसामर्थ्यात् उच्यते तदेव कथयति अग्रे व्याख्याता डाचि बहुलं द्वे भवतः इति बहुलग्रहणात् अव्यक्तानुकरणस्य एव डाचि द्वित्वम् एवं खलु अव्यक्तानुकरणस्य एव तत्र डाचि सति द्वित्वं भवति इति भावः न तु तदन्तस्य इत्यर्थः तदन्तस्य न भवति अव्यक्तानुकरणान्तस्य न भवति इति किमुक्तं बहुलग्रहणात् अव्यक्तानुकरणस्य एव डाचि सत्यं न तु तदन्यस्य ओहो अहमेव दुष्टं पठन् अस्मि तदन्तस्य इति नास्ति तदन्यस्य नाम तस्मात् भिन्नस्य न भवति इति भावः तदेव मम तु अहं चिन्तने पतितः कथं भोः एवम् अस्तु आम् तर्हि कथयति अग्रे द्वितीयं तृतीयं कर्षणं करोति मूले द्वितीयं तृतीयं कर्षणं करोति द्वितीया करोति तृतीया करोति इति एवं खलु नाम एकवारं कर्षणं करोति पुनः तस्य समीकरणं करोति वृषभाभ्यां क्रियते खलु अद्यत्वे तु यन्त्रैः आरब्धं सर्वत्र पुनः द्वितीयवारं करोति पुनः तस्य समीकरणं करोति अतः तत्र द्वितीय तृतीय इति यौ शब्दौ स्तः इति आभ्यां शब्दाभ्यां तत्र डाच् प्रत्ययः भवति क्रियः योगे अतः द्वितीया करोति तृतीया करोति द्वितीय डाच् तृतीय डाच् डाचि सति टेर् लोपः भवति द्वितीय आ तृतीय आ क्रियः योगे डाजन्तानां तत्र गतिसंज्ञा भवति अतः धातोः प्राक् प्रयोगः अवगन्तव्यः द्वितीया करोति तृतीया करोति इत्यादिषु तृतीय शम्ब शब्दः अस्ति तृतीयः शब्दः प्रथमः शब्दः द्वितीयशब्दः तस्य उदाहरणं दृष्टं द्वितीया करोति द्वितीयशब्दः तृतीयशब्दः तस्य उदाहरणं दृष्टं तृतीया करोति चतुर्थशब्दः शम्बशब्दः वर्तते तस्य उदाहरणम् अग्रे ज्ञास्यते शम्बशब्दः प्रतिलोमे इति कथयति व्याख्याता कथयति शम्बशब्दः प्रतिलोम वर्तते इति शेषः नाम प्रतिलोमार्थे वर्तते इति भावः कथयति
अनुलोमं मूले पश्यन्तु। अनुलोमं कृष्टं क्षेत्रं पुनः प्रतिलोमं कर्षति, शम्बा करोति, शम्बा करोति। बीजेन सह कर्षति, तत्र तद् अग्रे आगमिष्यति। बीजाकरो तत् तस्य उदाहरणं। तर्हि पश्यन्तु, अनुलोमं कृष्टं क्षेत्रं पुनः प्रतिलोमं कर्षति, अर्थात् अत्र कः भावः? एतत् कर्म अहं कृतवान् अस्मि, अतः एतदुदाहरणम् इतोपि सम्यक्तया बोधयितुम् अथवा अवगन्तुं शक्नोमि। किं कुर्मः? कृषिक्षेत्रे वृषभाभ्यां तत्र क्षेत्रस्य भागद्वयं भवति इति चिन्तयन्तु, वामभागः दक्षिणभागः। आदौ वामतः कर्षणस्य आरम्भं कुर्मः। एकवारं कर्षणं समाप्तं, घण्टाभ्यन्तरे वा अर्धघण्टाभ्यन्तरे वा। तदनन्तरं तस्य समीकरणं कुर्मः। सम्यक्। समीकरणानन्तरं पुनः वामभागादेव कर्षणस्य आरम्भं न कुर्मः, न, दक्षिणभागात् कर्षणस्य आरम्भं कुर्मः। तत्र रहस्यं भवति। मध्ये कश्चन भागः यदि त्यक्तः स्यात् कर्षणवेलायां, तस्यापि सम्यक्तया कर्षणं भवति, किञ्च मृद् सम्यक्तया इतस्ततः व्यवस्थितं भवति, मिश्रितं भवति, मृदः गुणः वर्धते। तदेव एकेन क्रमेण कर्षणम् अनुलोमं कर्षणं, प्रतिलोम नाम विपरीतक्रमेण कर्षणं प्रतिलोमम् इत्युच्यते। अतः तदेव अनुलोमं कृष्टं क्षेत्रं पुनः प्रतिलोमं करोति इति अर्थः भवति। कस्य? शम्बा करोति। यतः शम्बशब्दः प्रतिलोमार्थे वर्तते इति भावः। समीचीनम्। इति शम्बशब्दः नाम तृतीयशब्दः यः पठितः तत्सम्बद्धम् उदाहरणमपि प्रदत्तं। चतुर्थः शब्दः वर्तते तत्र बीज इति। द्वितीयशम्ब बीजात् इति बीजशब्दः। व्याख्याता इङ्गितं करोति, बीजेन सह कर्षति, मूले पश्यन्तु। बीजेन सह कर्षति, बीजा करोति। कोऽर्थः कथयति? आदौ कृषिक्षेत्रे कुलुत्थादिबीजानां वापे कृते, नाम तेषां वपनं करोति, क्षेपणमेव, क्षिपति सर्वत्र बीजान्, अथवा वापं करोति वापे कृते। पुनः बीजैः सह कर्षणं प्रसिद्धम्, एवं खलु? अतः मम बाल्यत्वम् अत्र स्मर्यते। पिता अथवा पितृव्यः आदौ बीजानां तत्र वापं करोति स्म, तदनन्तरं पुनः तत्र कर्षणं क्रियते स्म। सा प्रक्रिया प्रसिद्धा वर्तते। अधुना तु यान्त्रिकं सर्वं, यन्त्रमेव बीजानां वापं करोति, अनुपदमेव अनुक्षणमेव कर्षणमपि कुर्वद् गच्छति। अस्तु, आधुनिके काले अपि तत्र भवितुम् अर्हति, बीजा करोति, एवं खलु? अतः तदेव बीज इत्यस्मात् डाच् भवति, बीजा करोति इति रूपं तत्र सिद्धं भवति। अग्रे कथयति, कर्षात्त्वत इति सूत्रे, कर्षात्त्वत इति सूत्रभाष्यप्रामाण्यात् कृषधातुः शब्विकरणोऽस्ति, एवं खलु? शब्विकरणः अपि वर्तते। तेन शविकरणत्वात्, नाम शब्विकरणः अस्ति, अतः शविकरणत्वात् कृषतीत्येव युक्तमिति न शङ्क्यम्। एवं खलु? कर्षति इति प्रयोगः कृतः खलु मूले। तुदादिगणस्थः वर्तते, अत्र तु शब्विकरणप्रत्ययः भवति, अतः कृषति इत्येव प्रयोगः क्रियतां। कथं तत्र कर्षति इत्युच्यते इति चेत् तदेव कर्षात् त्वतः घञोन्तदात्तः इति सूत्रे भाष्यप्रामाण्यं भवति। तत्र कृषधातुः शब्विकरणः भवति, नाम शब्विकरणः अयं धातुः भवति, अतः कर्षति इति प्रयोगः अपि सिद्धो भवति इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च
तद्धितेषु स्वार्थिकप्रकरणस्यास्य अस्माकं क्रमे 18 पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।